नमः। ओम मातृशक्तये नमः। ओम असतो सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मामृतंगमय। ओम शांति। सप्तमी हारिणो धर्मे हरणे उदात्त प्रकरणं प्रचलति यत्र प्रकृत्या बगालम् इति यावत् आदिरुदात्तो भवति। सप्तमी हारिण सप्तम्यन्तं हारिवाची च पूर्वपदं धर्मव्याची वाचिनी हरण शब्दाद् अन्यस्मिन् उत्तरपदे आदुदात्तं भवति। हरण धर्म्यं हरणं धर्म्यं बहु प्रकारकं भवति। तद् हरणम् अपि एकः प्रकारः अस्ति तस्य धर्म्यस्य। तद्वर्जिते हरणवर्जिते धर्मवाचिनी आदुदात्तं भवति। हारीति देयं यः स्वीकरोति सो अभिधीयते। हारी सप्तम्यन्तं हारीवाची यः देयं स्वीकरोति सोपि सो अभिधीयते। धर्म्यमिति आचार नियतं देयम् उच्यते। परंपरायुक्तं क्वचित् किमपि देयं निश्चितं भवति स्म तत् धर्म्यम् उच्यते स्म। धर्मो हि अनुवृत्त आचारः। धर्म यदा अनुवर्तमानो भवति स आचार इति उच्यते। आचारेण नियतम् आचार नियतम् तदनपेतं तेन वा प्राप्यम् तेन तस्माद् अनपेतं तेन वा प्राप्यम् आचारः धर्मः भवति। स्तूपे शाणः स्तूप इत्यत्र कश्चित् स्तूपः भवति स्म तत्र एकः शाणः दीयते स्म। मुकुटे राजमुकुटे कार्षापणं दीयते स्म। हले हल विषये यस्य पार्श्वे हलं भवति स्म हलः भवति स्म तेन द्वौ पादौ दातव्यौ भवता। त्रिपदिका क्वचित् त्रयः पादा दातव्या। दृषदी मासका दृषदी इति गृहे या चक्की भवति दृशत् शब्देन उच्यते। तत्र मासः एक मासः तत्र देयं भवति स्म। एवं विविधेषु प्रसंगेषु तत्र परंपरया किमपि देयरूपेण सुनिश्चितम् आसीत्। संज्ञामिति सप्तमी समासः कारनाम्नी च इति विभक्तेर् हलु। कारनाम्नी इमे कररूपेण दीयन्ते स्म। धर्म्यमिति आचार नियतं देयम् इति उच्यते। आचारे नियतम् इति आचार नियतम् आचारेण वा नियतम् आचार नियतम्। यद आचार वशाद अवश्य कर्तव्यं तद आचार नियतम्। तस्य आचारः कश्चित् आसीत् तन्नियतं। कथं पुनराचार नियतं धर्मम् उच्यते। धर्मो हि अनुवृत्तः अनुवृत्तः इति व्यवस्थितः। धर्मो हि व्यवस्थितः आचार उच्यते। धर्मादनुपेतं धर्म्यम् अनुगतम् अनुपेतम् इति अनुगतं। धर्माद् यत् पृथक् भूतं न भवति अनुगतं भवति तद् धर्म्यम् उच्यते। तेन धर्मेण प्राप्यम्। हाँ सर। जी सर। तर्हि अत्र याज्ञिकस्वाहारी वैयाकरण अस्ति। याज्ञिकः कश्चित् भवति स्म तस्य एवं प्रचलनम् आसीत् अश्वः दीयते स्म याज्ञिक्याय। अस्य वैयाकरणाय हस्ती दीयते स्म। मातुलाय अश्वो दीयते स्म। पितृव्याय गवः
गो दीयते स्म, गौर दीयते स्म, तत् हारी रूपेण, हारी इति देयं यः स्वीकरोति सो हारी इति उच्यते न। हारी आवश्यक अर्थे णिनि अस्ति, धर्ममिति अर्थग्रहणम्, हरण प्रतिषेधात् तत्साचर्यात् हारी इति अर्थग्रहणम्। तर्हि हारी सप्तम्यन्तं हारीवाची च, याज्ञिक्यः हारी भवति स्म, वैयाकरण हारी भवति स्म, मातुल हारी भवति स्म, और पितृव्यः पूर्वपदं हारीवाची अस्ति अत्र। पितृव्यः देयं स्वीकरोति स्म, यः कश्चित् ददाति स्म किमपि तत् स्वीकरोति स्म। वैयाकरण हस्तिनं स्वीकरोति स्म, वैयाकरण सर्वाधिकः प्रशस्यते। मातुल अश्वं स्वीकरोति स्म, पितृव्या गां स्वीकरोति स्म, याज्ञिका। तो हारीवाची पूर्वपदम् आद्युदात्तं भवति एवम् उच्यते। तथा सप्तम्यन्तं पूर्वपदं तदपि आद्युदात्तं भवति। यथा मुकुटे कार्षापणं, मुकुटे इति राजमुकुटे इति स्यात्, राजमुकुटे आद्युदात्तं भवति। स्तूपे, मुकुटे, हले, दृश्यदीमासः, संज्ञामिति समासः सप्तमी समासः। कारनाम्नि च इति विभक्तेरलु, कारनाम्नि इति विभक्तेरलुक् अस्ति। कारनाम्नि इति विभक्तेरलुक्। क्वचिदयम् आचारो व्यवस्थितः, स्तूपादिषु शाणादि दातव्यम्, याज्ञिकादीनाम् अश्वादि इति दातव्यम्। आचारः नियतः आसीत्, व्यवस्थितः आसीत्। कश्चित् याज्ञिकः अस्ति तर्हि तस्मै दक्षिणायाम् अश्वः दातव्यः, कश्चित् वैयाकरणः अस्ति चेत् हस्ति दातव्यः। हस्ति तु दत्तं परं स कथं पालयति स्म, तदपि अति कष्टकरं भवति। एवं प्रचलनम अस्ति। हाथी तो मिल जाएगा पर हाथी को चराएगा कौन? धर्मे किम स्तंभे रमा, कर्म कर वर्धित का, अत्र अंतोदात्ता भवन्ति इमे। धर्मे सर्वम् अस्ति परं सप्तम्यन्तं पूर्वपदम् अस्ति, अथ च स्तंभे रमा सप्तम्यन्तं पूर्वपदम् अस्ति। तत्र हरण शब्दात् धर्म वाचिनी हरण शब्दात् अन्यस्मिन् उत्तरपदे, धर्मवाची उत्तरपदं स्यात्। धर्मवाची उत्तरपदं धर्म्य, धर्मादन्पेतं यत् आचार नियतम् अस्ति, परंपराया नियतम् अस्ति, यत् भवता एतद् दातव्यम् अस्ति, अस्य उपरि कर रूपेण दातव्यम्, अथवा सामान्य रूपेण तत्र प्रचलनम् आसीत्। कर्म कर वर्धित का, कर्म करो हारी भवति, सही वर्धितकं स्वीकरोति। कर्म करा या कार्यं करोति, वर्धितकम् इति भात इत्यादिकं स्वीकरोति। भोजनाय भात, भात भवति न वर्धितकः। स्तंभे रमा, स्तंभ इत्येतत् स्तंभ सप्तम्यन्तं न तु रम शब्दो धर्मवाची, अत्र रमा इति धर्मवाची नास्ति। वाडव हरणं, वडवाया अयं वाडव, अश्व भवति वाडव। रमणं करोति यस रम, स्तंभे रमे, स्तंभे घास इत्यादिकं भवति, झाड़ी इत्यादिकं भवति, तद् स्तंभ इति उच्यते। तत्र रमते हस्ति इत्यादिकं स्तंभे रमा हस्ति। स्तंभे रमणं करोति हस्ति, स्तंभे रमा। नहीं, द्वयम् अस्ति। सप्तम्यन्तं पूर्वपदम् आद्युदात्तं भवति, हारीवाची पूर्वपदम् आद्युदात्तं भवति।
धर्म उत्तरपदं भवति। धर्म यदा उत्तरपदं नास्ति तत् प्रत्युदाहरणम् अस्ति। स्तंभे इति स्तंभे रमा कर्मकर वर्धितका इति वर्धितको नाम मूले स्थूलो अग्रे सूक्ष्म ओदन पिंड यथा तत्र मूले स्थूल उपरि सूक्ष्म पिरामिड टाइप स कर्म कराय दीयते अन्यथा कर्म न कुर्यात् न तु अयं धर्म धर्म नास्ति अयं धर्मवाची उत्तरपदे नास्ति एतत्तु यदि कर्म कारयितव्यम् अस्ति चेत् भोजनं दातव्यम् ओदन पिंड वर्धतिका तो तत्र पक्वं भोजनं यद् भवति न तत्कृते प्रयुक्तः अयं शब्दः। वड्वाया एवं वाड्वा अश्व अस्ति बीजाश्व तस्य बीज निषेकात् उत्तरकालं शरीर पुष्ट्यर्थं यत् दीयते हरणम् इति तदुच्यते। वाडवहरणं वाडविति अश्वः बीजाश्व अस्ति तस्य कृते यद् किमपि दीयते स्म भोजनाय दीयते स्म चारा इत्यादिकं दीयते स्म किमस्ति अश्वानां चणकः अश्वानां कृते तेषां पुष्ट्यर्थं चणकः दीयन्ते न तर्हि तस्य बीज निषेकात् उत्तरकालं बीज निषेकात् गर्भाधानोत्तरकालं शरीर पुष्ट्यर्थं यद् दीयते हरणम् इति तदुच्यते। परोऽपिकृत सरो हारी स्वरेण बाध्यते विप्रच्छेदेन इति एतदत्र हरण इत्यनेन ज्ञाप्यते। पूर्व विप्रतिषेधे ज्ञाप्यते तेन वाडव हार्यम् इति हारी स्वर सिद्धो भवति। एवमुच्यते परोऽपिकृत स्वरो गतिकारको पदात् कृत इति हारी स्वरेण बाध्यते विप्रतिषेधेन इति पूर्व विप्रतिषेधेन इति एतद् अहरण इत्यनेन ज्ञाप्यते। नो चेत् कथं ज्ञाप्यते हरण शब्दः कर्म साधनो अस्ति क्वचिदयम् आचार व्यवस्थितः अस्ति एतदस्ति वाडवहरणं वाडवाय अश्वाय बीज निषेकात् उत्तरकालं शरीर पुष्ट्यर्थं योग्यं भोजनादि असनादि दातव्यम् इति ग्रामेषु अद्यापि प्रचलितम् अस्ति। हरण शब्दः कर्म साधना अत्र अस्मिन् स्वरे निवृत्ते कृत स्वरे प्राप्ते अनोभाव कर्मचना इति उत्तरपदम् अन्तोदात्तत्वं भवति। अनन्तं भाववाची कर्मवाची वा अन्तोदात्तं भवति। अनोभाव कर्मवचना अनोभाव कर्मवचना इति एकं शतम् एकं शतं 50 संख्याकं सूत्रम् अस्ति 50 अधिकम् एकं शतं। हरण शब्द कर्म साधना अत्र अस्मिन् स्वरे निवृत्ते कृत स्वरे प्राप्ते अनुभाव कर्मणा उत्तरपदन्तोदात्तं भवति। कृत स्वरे प्राप्ते अनुभाव कर्म वचना इति उत्तरपदं ल्युडन्तम् अन्तोदात्तं भवति। हरण शब्दो धर्मवाची भवति तथापि अहरणे इति प्रतिषेधात् न भवति। हरण शब्दो धर्मवाची तो अस्ति धर्मवाची अस्ति आचार नियमः अस्ति किमपि ग्रामेषु अथवा स्थान विशेषेषु यत् वृषभाय किमपि दातव्यम् अस्ति किन्तु हरणम् अस्ति अत्र हरण प्रतिषेधः कृतः इति कृत्वा वाडवहरणम् इत्यत्र तु किं भवति अन्तोदात्तम् एव भवति केन अनोभाव कर्म वचना इत्यनेन। परोऽपिकृत स्वरो हारीश्वरेण बाध्यते पूर्व विप्रच्छेदे इति एतद् अहरणे इत्यनेन ज्ञाप्यते। अहरण इत्यनेन कथं ज्ञाप्यते एवं ज्ञाप्यते यत् यदि पूर्व विप्रच्छेदो न स्यात् तदा पूर्व विप्रच्छेदो न स्यात् तदा अनोभाव कर्म वचना इति सूत्रेण अन्तोदात्तत्वम् एव भवेत्।
किमर्थम अहरण किमर्थम हरण प्रतिषेधम करोति आचार्य? यदि पूर्व विप्रतिषेधो न भवति तदा हरण प्रतिषेधस्य का आवश्यकता अस्ति? स्वतः एव परत्वाद अनुभाव कर्मवचना इति प्रवर्तिष्यते। तर्हि परत्वाद एवं स्वरो भविष्यति हरण प्रतिषेधेन किम? तो अत्र पूर्वपदानां स्वरो न आख्याता अप्रयोजनत्वात्। पूर्वपदानां स्वरो अत्र न व्याख्यायते, केवलम् आद्युदात्तः इति आद्युदात्तः इति एवं केवलम् एतावत् मात्रं निर्दिश्यते। आद्युदात्तं भवति आद्युदात्तं किं प्राप्तम् इति न व्याख्यायते अप्रयोजनत्वात्। वाडवहार्यं यदा भवति, वाडवहरणं वाडवहार्यं किं भवेत्? हार्यम् इति धर्मवाची अस्ति, अथ च तद् वाडव कृते प्रदीयते, अश्वाय प्रदीयते, तर्हि वाडव हार्यं हारीस्वर सिद्ध भवति। प्रकृतस्वर हारीस्वरो अस्ति, हारीस्वर इति आद्युदात्तस्वर उच्यते अनेन सूत्रेण यद् विधीयते। रि हलो ऋण्यत् इति हार्यं भवति। वाडवस्य हार्यं, वाडवस्य कृते हार्यं, वाडवहार्यम्। अन्यत्र बहुन एतत्तु बहुफलकं ज्ञापकमस्ति, यतोहि अनोभाव कल्पना यदा अस्य विषयो भविष्यति, यदा अस्य विषयो भविष्यति हारीवाची, यदा हारीवाची पूर्वपदं भवति, धर्मवाची उत्तरपदं भवति, कामं तत्र धर्मवाची अनोभाव कर्मवचना इति सूत्रस्य प्राप्तिरपि अस्ति चेत् अयमेव स्वर बलवान भविष्यति। अनोभाव कर्मवचना गतिकारकोपदात् कृत् इत्येवमादीनि सूत्राणि सन्ति। तानि अत्र यदा सप्तम्यन्तं पूर्वपदं भवति, नहीं हारीवाची पूर्वपदं भवति, हारीवाची पूर्वपदं भवति चेत् धर्मे उत्तरपदे सति हारीवाची पूर्वपदं भवति चेत् पूर्वपदमाद्युदात्तम् एव भविष्यति, न उत्तरपदं तुदात्तम्। अनेनैव सूत्रेण एवम् अस्ति न कि हरण प्रतिषेधेन एतत् ज्ञाप्यते, हरण प्रतिषेधेन एतत् ज्ञाप्यते। असूत्रस्य भागद्वयम् अस्ति। सप्तमी हारो धर्मे इति विधि भाग, हरण अहरणे इति निषेध भाग। हरण प्रतिषेधः किमर्थं क्रियते? यावता परत्वात् अनुभाव कर्मवचना इति प्रबल एव अस्ति। तेन ज्ञायते, प्रतिषेधेन ज्ञायते यत् पूर्व विप्रतिषेधः अत्र इष्यते। पूर्व विप्रतिषेधः अत्र इष्यते चेत्, पूर्व विप्रतिषेधः इष्यते चेत् अयं सुरः बलवान् अस्ति। अस्य किं प्रयोजनम्? अस्य प्रयोजनम् अस्ति यत् यथा वाडव हार्यम् अस्ति न, वाडव हार्यं शब्दो अस्ति, हरण इत्यस्य स्थाने हार्यम् अस्ति चेत् हरण इत्यत्र तो अनुभाव कर्मवचना इति सूत्रं प्रवृत्तं, परं वाडं हार्यम् इति अस्ति चेत् हारीस्वर सिद्धो भविष्यति। हरण प्रतिषेधेन एतत् ज्ञापकम् अस्ति। हरण प्रतिषेधस्य सार्थकता कदा भवति? यदा पूर्वे प्रतिषेधो अस्ति, नो चेत् परत्वात् सैव स्वरस्य। हरण शब्दस्य स्वरो अत्र न भवति अहरणे इति कथनेन। अहरणे इति उक्तम् इति कृत्वा अहरण प्रतिषेधात्, अहरणे इति प्रतिषेधात् अयं स्वरो न भवति। तत्र प्रश्नः उत्तिष्ठति यत् प्रतिषेधः किमर्थं क्रियते? परत्वात् सैव स्वरो भविष्यति। तेन ज्ञायते पूर्व प्रतिषेधेन अयं स्वरो बलवान् अस्ति। स्वार्थे प्रयोजनम् एतदस्ति, अहरणे इति प्रतिषेधकरणं सार्थकं भवति। अन्यत्र फलं किमस्ति? वाडव हार्यम् इति
हरण शब्दात् अन्यत् अस्ति हार्य शब्द। वाडौ हार्यम् इति हारीस्वर सिद्धो भवति, नो चेत् विप्रतिषेधात् गतिकारकोपदात् कृत् इति बलवान् स्यात्, सस्वर बलवान् स्यात्। न अवगतम्? हरण शब्द अत्र किमर्थं हरण शब्दम् अत्र प्रतिषेधं करोति? हरण शब्दस्य प्रतिषेधं किमर्थं करोति? यावता यावता परत्वात् सस्वर बलवान् अस्ति एव, हरण शब्दस्य आवश्यकता नास्ति। तत् प्रतिषेधं कुर्वाण आचार्य एतत् ज्ञापयति यत् अयं स्वर बलवान् अस्ति, कृत्स्वरात् अयं स्वर बलवान् अस्ति, तदर्थम् अहरणे इति ब्रवीति। यदि अहरणे इति नोच्येत तदा अहरणे इति नोच्येत तदा अयं स्वरः बलवत्, अस्य स्वरस्य बलवत्वात् अयमेव स्वरः स्यात्। यदि अयमेव स्वरः स्यात् तदा अनिष्टम् आपद्येत। हरण शब्दः यत्र हरण बाडव हरणम् इति उच्यते तदन्तोदात्त स्वरः इष्यते, नो चेत् वाडव हरणम् आद्युदात्त स्वरः स्यात्। अन्तोदात्तम् इष्यते आद्युदात्त स्यात्। तर्हि हरण प्रतिषेधस्य सार्थकता कदा भवति? यदा पूर्वविप्रतिषेधो अस्ति। तेन किम् अन्यत् किं सिद्धं भवति? तेन वाडौ हार्यम् इति सिद्धं भवति। हार्यम् इति तदस्ति। हार्यं किम् अस्ति? यत् हार्यं किम् अस्ति? हारिणे यद् दीयते तद् धर्मवाची अस्ति हार्यम्। हारिणे दीयते तद् हार्यम्। हारिको अस्ति वाडौ। हार्यं किम् अस्ति? यत् तस्मै दीयते। वाडवा यद् दीयते धर्म्यं, धर्मयुक्तम् अस्ति हार्यम्। यत् लोके ग्रामेषु स्थान विशेषेषु यत् आचार नियतः अस्ति, यत् भो पंचशेट्कम् अस्मै चणकः दातव्यः, एवं एवं कश्चित् नियमः अस्ति, तर्हि स तद् हार्यम् इति उच्यते। वाडौ हार्यम् अस्मिन् सूत्रे यदि अयं नियमः न क्रियते, पूर्वविप्रतिषेधेन हारीस्वरो बलवान् अस्ति, तर्हि वाडौ हार्यम् इत्यत्र गतिकारकोपदात् कृत् कृदुत्तरपद प्रकृतिस्वरः स्यात्, न तु अयं स्वरः। उदाहरण में देखेंगे तो ज्यादा ठीक है, अन्यत्र फल को दूसरे उदाहरणों में देखेंगे तो ज्यादा आसानी से मिलेगा। परिस्थितयः भिन्न भिन्न भवन्ति, तत् किमस्ति? अत्रापि वर्गद्वयम् अस्ति न अस्य सूत्रस्य। प्रतिषेध रूपम् अस्ति एकः वर्गः, अपरः विधिरूपः अस्ति। तर्हि हरण प्रतिषेधः किमर्थं क्रियते इति उच्यते। प्रतिषेधः किमर्थं न कर्तव्यः? यतोहि परत्वात् अनोभाव कर्मजना इति बलवान् वस्ति एव, तर्हि किमर्थं करोति? तदाचार्य ज्ञापयति यत् हारीस्वर बलवान् अस्ति, तर्हि हरण प्रतिषेधः कर्तव्यः एव भविष्यति, नो चेत् हारीस्वर एव बलवान् स्यात्। वाडव हरणम् इत्यत्र आद्युदात्त एव स्यात्, अन्तोदात्त इष्यते आद्युदात्त स्यात्। अनेन ज्ञापनेन क्व लाभो भवति? वाडव हार्यम् इति शब्दे लाभो भवति। वाडव हार्यम् इत्यत्र यदि अयं नियमः न स्यात्, पूर्वविप्रतिषेधेन हारीस्वरो बलवान् अस्ति चेत् अत्र वाडव हार्यम् अन्तोदात्त एव स्यात्, आद्युदात्त न स्यात्। युक्ते च युक्तवाचिनी समासे पूर्वपदम् आद्युदात्तं भवति। गोवल्लभ, अश्वबल्लभ, बल्लवादय शब्द गवादीनां पालकवचनः। गोवल्लभ गोपालका, अश्वबल्लभ गोमणिंद, गोमणिंद का है गोसंख्य, अश्वमणिंद गोमणिंद, मणिंद सर्वे यते पालका उच्यन्ते, अश्वसंख्य।
युक्ते इति समाहिता कर्तव्ये तत्परा इति स उच्यते। अणि नियुक्ते इत्यत्र तु युजिर्योगे। युक्ते इति समाहिता कर्तव्ये तत्परा उच्यते। अणि नियुक्ते इति सूत्रे तु युजिर्योगे अस्ति। युक्त युज् समाधो अस्ति अत्र। अस्मिन् सूत्रे युक्त शब्देन समाहिता उच्यते, तत्परा उच्यते, कर्तव्ये तत्परा। तीनों शब्द का अर्थ अलग ही है, मतलब संख्या। बालक अस्ति मणिन्दः गोसंख्य अश्वसंख्य गोवल्लभ गवां मणिन्द गोमणिन्द मणिं ददाति इति मणिन्द गवां वल्लभ षष्ठी समासः अस्ति। वल्लभ शब्द में धातु क्या है? वल्लभ वल्लभ इति वय प्रकरणे अन्येभ्यो विदृश्यते इति वय प्रत्ययः। वल्ल शब्दो अस्ति, वय प्रत्ययो अस्ति। वल्लभ बल्ल शब्दात् वय प्रत्ययो अस्ति। बल धातु लय प्रत्यय पुनः बल्ल शब्दात् वय प्रत्यय। मणिं ददाति इति मणिन्द द धातु क प्रत्यय। समीख्या संख्या गो संख्या संपूर्वक ख्या धातु क प्रत्यय। गतिकार को पदार्थ कृत इति प्राप्ते पूर्व पदस्य अंतोदात्तार्थम वचनम। इसमें से किसी धातु का अर्थ तो अलग समझ में आ रहा है। गो अश्व सानिध्य तथार्थ गो वल्लभ अश्व वल्लभ। मणिंद रूढ़ी शब्द आ जाता है। हाँ, विभाषा अध्यक्षे अध्यक्ष शब्दे उत्तर पदे विभाषा पूर्व पदमादुदात्तं भवति। गवाध्यक्ष स्वाध्यक्ष अध्यक्ष परतः अध्यक्ष शब्दों समासे युक्त वाची एवं पूर्वेण सूत्रेण नित्ये प्राप्ते विकल्प। अध्यक्षो भी युक्त एव अस्ति। युक्ते च इति युक्तवाचिनी समासो अस्ति। पूर्वपदमादुदात्तं भवति, विकल्पेन अदुदात्तं भवति। पापं च शिल्पिनी विभाषादुदात्तं भवति। पाप शब्द शिल्पीवाची उत्तर पदे। जी अंतोदात्त किससे हुआ है? ये समासांत से गवाध्यक्ष विभाषा में। बिल्कुल समासस्य अंतोदात्त। पापं से शिल्पिनी पाप शब्द शिल्पीवाचिनी उत्तर पदे विभाषादुदात्तं भवति। पाप नाभित पाप कुलाल पापाण के कुत्सित इति पाप शब्द प्रतिपदोक्त समासः। समानाधिकरण समास है षष्ठी समास न भवति। पापस्य नापित पाप नापित तत्र तु अंतोदात्त एव भवति। पापमिति स्वरूप ग्रहणम शिल्पिनी इति अर्थ ग्रहणम व्याख्यानात् शिल्पीवाची एवं अस्ति। पापमिति स्वरूप ग्रहणम। गोत्रांते वास्यमाण ब्राह्मणेषु क्या अर्थ हुआ गुरुजी पाप नापित है? पापी नाई पापी कुमार। जब षष्ठी करेंगे तो पापी का किसी पापी का नाई है ये हैं? कोई पापी है उसका नाई है।
एक तो नाई को पापी बताएं, एक जिसकी हजामत करता है उसको पापी कह करके, ये पापी आदमी का नाई है। गोत्रांते वासी मानव ब्राह्मणेषु क्षेपे, गोत्रवाचिनी अंतेवासी वाचिनी उत्तर पदे। गोत्रवाचिनी अंते अंतेवासी गोत्रांतेवासी, गोत्रवाचिनी अंतेवासी वाचिनी मानव ब्राह्मणयोश्च क्षेपवाचिनी समासे पूर्वपदम आद्युदार्थं भवति। जंघावात्स्यायो जंघादानं ददानि अहमिति वात्स्या संपद्यते स जंघावात्स्य इति क्षिप्यते। भार्या सुश्रुत सुश्रुतापत्यस्य भार्या प्रधानतया क्षेपः। अत्र निंदा अस्ति, गोत्र प्रत्यांतो अस्ति, अत्र वात्स्य मतलब सप्तम्यंतम परे अन्वेष्यते न, गोत्रांते वासी मानव ब्राह्मणेषु परता, गोत्रवाचिनी परता, अंतेवासी वाचिनी परता, मानवे परता, ब्राह्मणेषु परता, क्षेपवाचिनी समासे पूर्वपदम आद्युदात्तं भवति। तर्हि वात्स्य शब्द गोत्र प्रत्यांतो अस्ति, वत्सस्य गोत्रापत्यं वात्स्य, तत्र क्षेपवाची समासः अस्ति जंघावात्स्य, यो जंघादानं ददानि अहम् इति, जंघादानं ददानि इति ददानि अहमिति वात्स्य संपद्यते, स जंघावात्स्य इति क्षिप्यते। वात्स्य इसलिए बन रहा है, शुभ शुभ समासः अस्ति। जंघादानं किमपि आचार नियतं देयम् उच्यते, तद् ददानि अहम् इत्यतो अभिप्रायेण वात्स्य संपद्यते। वात्स्योऽहम् अस्मिन्, वात्स्योऽहम् इति अभ्युपगच्छति यः स जंघावात्स्य इत्यं निन्द्यते। निंदा अस्ति, जंघादानं किमपि आचार नियतं देयम् उच्यते, जंघादानम् आचार नियतं देयम् उच्यते, जंघादानं ददामि ददानि अहम् इति वात्स्यः संपद्यते। जंघावात्स्य अवात्स्यस्यापि सतो जंघादानं प्रति वात्स्यत्व अभ्युपगमः। वात्स्य शब्दोऽयं गर्गादि। तर्हि आचार नियतम् अस्ति जंघादानं किमपि किमपि आचार नियतम् अस्ति, तद् सम्प्रति तु ज्ञानं नास्ति, किमस्ति? गोत्रान्ते वासिनोरर्थग्रहणम् इतरयोः स्वरूपग्रहणम्। मानव शब्दे स्वरूपग्रहणम्, ब्राह्मण शब्दे भी स्वरूपग्रहणम्। अपत्याधिकारादन्यत्र लोकं गोत्रमित्यनेन लौकिकम् अपत्यमात्रं गोत्रं गृह्यते। जंघादानं जंघादानं कर्माणि इति ओदन पाकं पचति इति वत्। जंघादानं कर्माणि ओदन पाकं पचति, यथा ओदन पाकं पचति इति प्रयोगो भवति तथा ओदन जंघादानं कर्माणि। अत्र श्राद्धादौ वात्स्यानाम् एव पादप्रक्षालनं क्रियते। अच्छा, श्राद्धादि यदा श्राद्धादयः भवन्ति तदा वात्स्यानाम् एव पादप्रक्षालनं क्रियते। तत्र अवात्स्यः सन् वात्स्योऽहमिति ब्रूते, वात्स्यानां तत्र भवति पादप्रक्षालनं, परम् अवात्स्योऽपि मिथ्याभाषणं करोति यत् वात्स्योऽहमपि वात्स्यः अस्मि। तर्हि तल्लाभाय से जंघावात्स्य इति क्षिप्यते, तस्य निंदा क्रियते। तथैव अग्रे भी भार्या सुश्रुता। ये वात्स्य की निंदा नहीं है, ये कोई जो अपने को झूठा वात्स्य कह रहा है उसकी मिथ्या भाषणस्य निंदा अस्ति। मिथ्या भाषणं कृत्वा तत्सम्मानं लभते। सुश्रुत अपत्यस्य भार्या प्रधानतया क्षेपः। सुश्रुत अपत्यस्य भार्या प्रधानतया क्षेपः अस्ति। वशा ब्राह्म
ब्राह्मकृतेय सुश्रुतस्य यदपत्यम तो भार्या प्रधानतया निंदा क्रियते भार्या प्रधानम सुश्रुतो भार्या सुश्रुत अण अस्ति सुश्रुतो अपत्यम सुश्रुत अण अस्ति भार्या प्रधानम सुश्रुतो भार्या सुश्रुत समानाधिकरण समास अस्ति प्रधान शब्द से लोप अग्रे अस्ति वसा ब्राह्म कृतेय तेन संख्यान समास अस्यापि वसा प्रधानतया ब्रह्मकृत अपत्यस्य क्षेप वसा मनी वंध्या भार्या श्रोश्रुतवत् समास वसा शब्द से अस्ति वंध्या भार्या वसा ब्राह्मकृतेय ब्रह्मकृत शब्द शुभ्रादिषु पठ्यते तर्हि ढक् भविष्यति ब्राह्मकृतेय वसा प्रधान ब्राह्मकृतेय इति वसा ब्राह्मकृतेय वसा वंध्या भार्या भवति न तत् प्रधान अस्ति ब्राह्मकृतेय ब्रह्मकृत किमस्ति ब्रह्मकृतस्यापत्यम् कृतस्यापत्यम् इति ब्राह्मकृतेय स वसा प्रधान अस्ति वंध्या भार्या प्रधान अस्ति इति कृत्वा निन्द्यते शब्द क्या है ब्रह्मकृतेय या ब्राह्मकृतेय शब्दो अस्ति ब्रह्मकृत शब्दात ढक जाता है तरी आदि अच्छा स्थाने वृत्ति है अंतेवासी कुमारी दाक्षात्रापि अंते निंदा अस्ति अत्र कुमारी दाक्षा कंबल चारायणीय कंबल प्रधान चारायणीय कंबलम अधिगंतुम कंबलम प्राप्तुम चारायण आचार्यस्य शिष्या भवति कुमारी दाक्षा दक्षिण प्रोक्तम दाक्षम तद अधीते दाक्षा दाक्षे छात्रो दाक्षा तत्र कुमार्यादि लाभ कामा ये प्रोक्तानि दाक्ष्यादि भी प्रोक्तानि शास्त्राणि अधीयते तत्शिष्यतां वा प्रतिपद्यन्ते त एवं क्षिप्यन्ते कुमारी दाक्षा कुमारीं लब्धुम लाभ काम ये दाक्ष्यादि भी प्रोक्तानि शास्त्राणि अधीयते और घृतरोढ़िया घृतम लब्धुम रोढ़ीय आचार्यस्य शिष्यत्वम् अंगीकरोति ओदन प्रधाना पाणिनीय ओदनम लब्धुम पाणिनीय शालां गच्छति ओदन पाणिनीय सब किसको कह रहे हैं जो इसके लिए जा रहा है उस निंदा अर्थ में या निंदा एवं कृत्वा क्षिप्यते यदयम् अध्ययनार्थं पाणिनीय शालां न गता अयं तु ओदनं लब्धुं गता ओदन सुप्सुपा समासः अस्ति यथा कंबलं लब्धुं तत्र गता ओदनं लब्धुं तत्र गता कुमारीं लब्धुं दाक्ष्यादीनां शास्त्रम् अधीयते ओदन पाणिनीय कुमारी आदि लाभ कामा ये ते निंद्यन्ते मानव भिक्षा मानव भिक्षां लप्स्यामीति मानवो भवति भिक्षा मिलेगी तो मानव हो गया से वही समस्या है जो आज भी है समस्याएं एक जैसी हैं अनादि काल से पहले भी लोग यही करते थे दासी ब्राह्मण वृषली ब्राह्मण भय ब्राह्मण दास्या कामयिता ब्राह्मण दासी ब्राह्मण क्षिप्यते वृषली ब्राह्मण भय ब्राह्मण यो भयेन ब्राह्मण संपद्यते अत्र यस्य अन्यत् समास लक्षणं नास्ति सुप सुपा इत्येव तत्र समासः कर्तव्यः गोत्रादिषु इति किं दासी श्रोत्रिय गोत्रादिषु इति किं दासी श्रोत्रिय गोत्रादि न सन्ति अत्र गोत्र निंदा तो अस्ति अत्र परं गोत्र अंतेवासी मानव ब्राह्मण इमे
शब्दाः न सन्ति श्रोत्रिय शब्दो अस्ति अन्तोदात्तो भवति दासी श्रोत्रियात् दासी ब्राह्मणवदेव अस्ति दास दासीं प्राप्त दास्याः कामयिता ब्राह्मणो दास्याः कामयिता श्रोत्रिय आत्मानं प्रस्तौति क्षेपेतिज्ञं परं ब्राह्मण उदाहरणं स्यात् न तु महाब्राह्मण किम् उदाहरणमस्ति महाब्राह्मण क्षेपेतिज्ञं परं ब्राह्मण इति मया लिखितमस्ति पृथक् स महाब्राह्मण इत्यस्य स्थाने परं ब्राह्मण अन्तोदात्तः यतो हि महाब्राह्मण तो निंदावाचक एव अस्ति परं ब्राह्मण क्षेपवाचक न स्यात् एवं भूतम् उदाहरणं भवेत् महाब्राह्मण शब्दस्तु निंदावाचक एव अस्ति परं ब्राह्मण निंदावाचक नास्ति अंगानि मैरे शब्द उत्तर पदे तदंगवाचिनी पूर्व पदानि अद्युदातानि भवन्ति गुड मैरेय मधु मैरेय मध्य विशेषे मैरेय तस्य गुड विकारस्य गुडो अंगम भवति मैरे शब्द उत्तर पदे तदंगवाची पूर्व पदानि अद्युदातानि भवन्ति अंगवाची यदा मधु मैरेय मधु अंगवाची अस्ति मैरेयस्य मध्य विशेष अस्ति मैरेय तस्य गुड विकारस्य गुडो अंगम भवति गुड मैरेय मधु अंगम भवति मधु मैरेय मधु विकारस्य मैरेयस्य मधु विकारस्य तस्य मधु अंगम मधु न स्यात् मधु विकारस्य मधु इति न स्यात् मधु विकारस्य तस्य मधु अंगम मधु विकारस्य पश्चात् मधु अपि लिखितम् मधु विकारस्य पश्चात् किं मधु अपि लिख्यते अत्र किमस्ति मधु विकारस्य मधु विकारस्य पश्चात् मधु कुत्र अस्ति नास्ति एवं वक्तव्यं भवता कि नास्ति अत्र तु मधु मधु विकारस्य तस्य मधु विकारस्य पश्चात् तस्य अस्ति न तु मधु अस्ति अंगानि इति किं परं मैरेय अंगवाची नास्ति परं शब्द मैरेय इति सुरा अस्ति मैरेय तस्य यत् घटक द्रव्यम् अस्ति न येन मैरेय निर्मीयते तदंगम् अत्र गृह्यते क्वचित् मधुना मैरेय निर्मीयते क्वचित् गुडेन निर्मीयते एवमस्ति मैरेय इति किं पुष्पासव फलासव अत्र आसव इति उच्यते पुष्पाणाम् आसव मैरेय नास्ति अत्र अंगानि इति किं परं मैरेय अंगभूतं नास्ति अत्र अंगम् इति आरम्भकम् उच्यते मैरेय आरंभक मैरेय को बनाने वाला द्रव्य घटक द्रव्य मधु से बनाएगी शराब गुड़ से बनाएगी गुड़ मैरेय मधु मैरेय सुरावर्ज्यम मध्यम मैरेयम इति अभिधीयते परमत्र न्यासकारेण तो ये लिखितम् सुरा से वर्ज्य जो मध्य है मतलब आजकल जैसे कहें तो क्या आता है वो एक जो नीरा बोलते हैं नीरा नहीं एक वो आता है ना जो जिसमें कम होता है अल्कोहल बियर तत्र वयं गतवन्तः किमस्ति कोरिया प्रदेशे तत्र होटल मध्ये स्थापितवन्तः तत्र प्रातःकाले अहं जलम् अन्वेषयामि तत्र
तदासीत् अहं तु न जानामि स्म एतत् बियर् अस्ति अथवा किमपि अन्यत् अस्ति तत्र प्रातःकाले पुनः मया तत् पीतं पुनः किञ्चित् एवम् एवम् अनुभवः भवति स्म यत् किञ्चित् किमपि भवति न हल्का स्मेल और टेस्ट दोनों हो। भक्ताख्यास्तदर्थेषु भक्तमन्नं तदाख्या तद्वाचिनः शब्दः तदर्थेषु उत्तरपदेषु अन्नार्थेषु उत्तरपदेषु आद्युदात्ता भवन्ति। अन्नार्थेषु उत्तरपदेषु भिक्षाकंस श्राणाकंस भाजीकंस भिक्षादयो अन्नवचनाः। भक्तमन्नं तदाख्याः तद्वाचिनः शब्दाः अन्नार्थेषु उत्तरपदेषु आद्युदात्ता भवन्ति। भक्ता इति भक्ताख्यास्तदर्थेषु भक्तमन्नं भवति तदाख्या शब्दः तदर्थेषु अन्नार्थेषु उत्तरपदेषु यथा भिक्षाकंस अत्र भिक्षा षष्ठी समासो भिक्षाणां कंस तदी तदर्थक उत्तरपदे अस्ति कंस उत्तरपदे अस्ति आद्युदात्ता भवन्ति भक्ताख्याः अन्नवाचिनः। कंस इति पात्रं स्यात् भिक्षाकंस श्राणाकंस भाजीकंस भिक्षादयो अन्नवचनाः भिक्षादय अन्न वचनाः सन्ति कंसस्तु पात्रं स्यात्। भिक्षा का कंस पात्र श्राणा नहीं भिक्षा संबंधी पात्र अर्थात जिसमें भिक्षा डालते हैं। भिक्षा के लिए पात्र षष्ठी संबंध तो सभी में ठीक ही है। भिक्षा का पात्र है ये। श्राणाकंस भाजीकंस भिक्षादयो अन्नवचनाः भिक्षादया अन्नवचनाः सन्ति। भाजी क्या है? भाजी तो साग भाजी श्राणा पका हुआ वही यवागु वगैरह। भक्ताख्या इति किं समासशालय सहभोज संबंधी शालय भक्ताख्या भो अन्नाख्या नास्ति समास तदर्थेषु वाची तो अस्ति समसनं समास इति क्रियामात्रम् उच्यते न द्रव्यं समास इति सहभोज संबंधी शाली है ये सहभोज संबंधी शाली समासनं समास अशुभोजने समसनं क्रियामात्रम् उच्यते भक्त व्यवच्छेदं करोति मात्र शब्देन क्रियामात्रम् उच्यते भक्तं नास्ति द्रव्यं नास्ति तदर्थेषु इति किं भिक्षा प्रिय बहुब्रीहि अयमत्र पूर्वपदन्तोदात्तम् भिक्षा है प्रिय जिसको तदर्थवाची नास्ति अत्र प्रिय शब्द भक्ताख्याः तदर्थेषु इति उक्तं भिक्षा भिक्षा के लिए नहीं है उत्तर पद यहाँ पर भिक्षा प्रिय है जिसका बहुब्रीहि अयमत्र पूर्वपदन्तोदात्तम् तरी गो विडाल सिंह सैंधवेषु माने गो गवादिषु उपमानवाचिषु उत्तरपदेषु पूर्वपदम् आद्युदात्तं भवति यथा धान्य गवा हिरण्य गवा भिक्षा विडाल तृण सिंह काष्ठ सिंह शक्तु सैंधव पान सैंधव गो विडाल सिंह सैंधवेषु परता उपमानवाचिषु परता पूर्वपदमाद्युदात्तं भवति धान्य गवा इति धान्य गो रिव हिरण्यं गोरिव भिक्षा विडाल इव एते उपमानवाचिनः सन्ति उपमानवाचिनः उत्तरपदेषु पूर्वपदमाद्युदात्तं भवति धान्य धान्यं गौरिव उपमान शब्दस्य सह गवादिभिः प्रत्येकं सम्बन्धात् एकवचनम् उपमाने इति एकवचनं कथमस्ति प्रत्येकं सम्बन्धात् तथा च
किमस्ति धान्यं गौरिव हिरण्यं गौरिव भिक्षा विडालइव तृण तृण सिंहइव काष्ठ सिंहइव तृण सिंह काष्ठ का सिंह तृण का सिंह भिक्षा विडालइव सक्तुरिव सक्तु सैंधवाइव पान सैंधवाइव धान्यं गौरीवीति विक्रिय व्याघ्रादेर आकृतिगणत्वात् उपमितं व्याघ्रादिभिः समासा उपमानार्थोपि यथा संभवं यथा प्रसिद्धि से योजयितव्या। उपमानार्थ जो है वो यथा संभवं यथा प्रसिद्धि से यथा लोके प्रसिद्धिर्भवति तद् योजयितव्या। गवाकृत्या सन्निवेशितं धान्य गौ शब्देन उच्यते। गो आकृत्या सन्निवेशितं धान्यं धान्य गौ शब्देन उच्यते। उपमाने किं परम सिंह गो की आकृति में धान्य आकृति संस्थानम सन्निवेशितम व्यवस्थापितम यथा प्रसिद्ध यस्य उदाहरणस्य यथा लोके प्रसिद्धि से तथा योजयितव्या। यथात्र अस्ति गोर यत् संस्थानं तेन सन्निवेशितं व्यवस्थापितं धान्यगौ शब्देन उच्यते। एवमन्यत्रापि यत् किञ्चित् सादृश्यं योज्यं यथा गोरचना विशेष अवयवानाम् एवं यस्य हिरण्यस्य तद् हिरण्यं हिरण्यगौ शब्देन उच्यते। गोरचना विशेष अवयवानाम् एवं यथा गोरचना विशेष अवयवानाम् एवं यस्य हिरण्यस्य तद् हिरण्यं हिरण्यगौ शब्देन यथा बिडाला अल्पप्राणा तथा ही भिक्षा यथा वा बिडाला क्वचित् भवन्ति न सर्वत्र तथा भिक्षापि भक्षा बिडाला एवं श्राण बिडालयो सादृश्यम एवं जातिकम योजितव्यम। सिंहाकृत्या सन्निविष्टम तृणम सिंह की आकृति में सन्निविष्ट तृणम तृण सिंहा सैंधवम शुक्लम एवं सक्तु सैंधवा सैंधवम शुक्लम एवं सक्तु सैंधवा एवं पान सैंधवा। ओम शांति शांति शांति। श्री गुरुभ्यो नमः। अनुगृहीता अल्प प्राण ऐसे भिक्षा भी क्वचित अल्पात् प्राप्यते।